गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम। समानम् उत्तरम्। उत्तरम् इति अनन्तरवाक्यं। तद् एकम् एकं मन्त्रं व्याख्याय भाष्यकारः ब्रूते अनन्तरमन्त्राणां व्याख्यानं समानं। समानम् इत्युक्ते तथैव, समानमित्युक्ते सेम् इति, तथैव इति। तत् प्राणेन, तत् प्राणेन अजिगृक्षत्, तच्चक्षुषा अजिगृक्षत्, श्रोत्रेण, तत्त्वचा, तन्मनसा, तच्छ्रोत्रेण इत्यादि। तेन तेन कारणव्यापारेण अन्नं ग्रहीतुम् अशक्नुवन्। तेन तेन इत्युक्ते तत्तत् कारणेन, तत्तत् तत्तत् करणेन, तेन तेन करणेन तत् अन्नं ग्रहीतुं प्रयत्य अशक्नुवन्, तद् ग्रहीतुम् अशक्नुवन् पश्चात् किमकरोत् इति अनन्तरमन्त्रेण उच्यते। तदपानेन अजिगृक्षत्। अपानमिति अपानमेव नोच्यते। अपानमित्युक्ते अन्तर्गामि मुखे, मुखे अन्तर्गामि वायुः इत्येव अर्थः। मुखेन अन्तर्गामि, अन्तर्गच्छन्ती वायुः, अत एव तदपानेन। अपानेन इत्युक्ते मया टिप्पण्यामुक्तं मुखेन अन्तर्गच्छता वायुना, मुखेन अन्तर्गच्छता वायुना अजिगृक्षत्, अजिगृक्षत् ग्रहीतुमैच्छत्। मन्त्रम् अन्वयमेव पठामि, भाष्येपि विशेषो नास्ति। आदौ एतत् पठित्वा तत् अग्रे भाष्यं पठिष्यामि। तदावयत्, आवयत् इत्युक्ते ग्रहीतुं शक्तवान् इति। तदन्नम् आवयत् मीन्स् अग्रहीत् इति। प्रकोष्ठे अस्ति अग्रहीत्, अशितवाञ्च, अगृह्णात्, अगृह्णात् अशितवाञ्च। वै शोषणे इति वै धातु तत्या कस्य धातोः रूपमिदम् इति ज्ञातुं तत्र प्रकोष्ठे मयोक्तम् अन्वये एव वै शोषणे इति प्रथमगणस्य धातोः इत्यस्य धातोः लङ् रूपमिदम् आवयत्। वै शोषणं, शोषणमकरोत्, शोषणमकरोदित्युक्ते आत्मनि एव प्रविलापयत् इति, आत्मन्नेव प्रविलापनम् अकरोत् इति। सैषो अन्नस्य ग्रहो यद्वायुः, अत एव यद्योऽयम् अपानो वायुः अस्ति, यद्वायुः इत्युक्ते यो वायुः अपानवायुः अस्ति स एषः अन्नस्य ग्रहः। ग्रहः इति शब्दः ग्राहकः इत्यर्थे प्रयुक्तः। अयमन्नः ग्रहः इत्युक्ते ग्राहकः। येषु बहुषु इन्द्रियेषु को ग्रहीतुं समर्थः अभवत्? येषु बहुषु इन्द्रियेषु अन्नं ग्रहीतुं को अभवत्? अन्तर्गच्छन्ति वायुः, मुखेन, मुखेन अन्तर्गच्छन्ति यो वायुरस्ति स वायुरेव ग्रहीतुं शक्तः अभवत्। एवं किल? अन्नायुर्वा एष यद्वायुः, अत एव अयं वायुः यद्वायुः मीन्स् अत यद्वायुः यो वायुः अन्नायुः अन्नजीवनः वै उच्यते स एष अपानवायुः। अयं वायुः अपानवायुरेव अन्नायुः, अन्नायुः इत्युक्ते अन्नजीवनः। अयम् अपानवायुः, अपानवायुरित्युक्ते अन्तर्गच्छन्ति वायुः मुखेन, मुखेन अन्तर्गच्छन्ति वायुः यो अस्ति सः अन्नायुः उच्यते। अन्नवायुः, अन्नवायुः इत्युक्ते नो अन्न आयुः इति अन्यः। आयुः इत्युक्ते जानासि? आयुः इति जीवनम्, आयुषः, आयुष्, आयुष्शब्दः तत् जीवनमुच्यते। अन्नायुः इत्युक्ते अन्नजीवनः। वायुः अन्नायुः, तत्र रैमिङ्ग् अस्ति पश्य, प्रास। आयुः अन्न अपानवायुः अन्नायुः इति अलङ्कारिकभाषा अस्तु। अन्नस्य ग्रहणं भाष्ये यदस्ति पश्यामि। अपानेन वायुना मुखच्छिद्रेण तत् अन्नम् अजिगृक्षत् तत् आवयत् तदन्नम् एवं जग्राह अशितवान्। तस्य शब्दस्य व्युत्पत्तिः तत् व्याकरणतः को धातुः इति नोच्यते। आवयत्, आवयत् इत्युक्ते तदन्नम् एवं जग्राह अशितवान्। तेन स एषः अपानवायुः अन्नस्य ग्रहः, अन्नग्राहकः इत्येतत् उच्यते। अन्नग्राहकः यद्वायुः यो वायुः अन्नायुः अन्नबन्धनः अन्नजीवनः इत्येतत्। यद्वायुः यो वायुः अन्नायुः अस्तु अन्नजीवनः, अन्नजीवनः इति प्रसिद्धः अयं वायुः इति। अस्तु, अनन्तरं पश्यामि। अत्र वाक्यं मन्त्रादनन्तरं सृष्टौ प्रवेशाय आत्मनश्चिन्ता इति शीर्षिका अस्ति, पश्य अधः अस्ति। तत् किञ्चित् परिवर्तितव्यं। मन्त्रात् पूर्वम्, एकादशमन्त्रात् पूर्वं स ईक्षता इति आरभ्यते खलु एकादशमन्त्रः। तन्मन्त्रात् पूर्वं लेखितव्यमासीत् इयं शीर्षिका। तन्मन्त्रात् पूर्वम् अत्र आगच्छेत्। प्रसिद्धं स एष वायुः इत्यनन्तरमेव इदागच्छेत्। अस्तु, अत्र लिखामि। सृष्टौ प्रवेशाय आत्मनश्चिन्ता। आदौ सृष्टिम् अकार्षीत्, तत्र लोकान् लोकपालांश्च अकार्षीत्, असृजत्, तेषाम् अन्नमपि असृजत्, तेषां अन्नात् पूर्वं किमुच्यते, अशनाया पिपासे, अशनाया पिपासा तेषां स्थानं दातव्यमासीत्। तैः पृष्टे स्थानं किं दत्तं? मनुष्यशरीरं दत्तं। मनुष्यशरीरम् इत्युक्ते विराट् शरीरमेव, मनुष्यशरीरं दत्तं। ततः अनन्तरम् अन्नं याचितम्, अन्नं तु दत्तम्। अन्नं ग्रहीतुम् ऐच्छत् केन? विविध इन्द्रियैः प्रयत्य अन्ततो गत्वा मुखेनैव ग्रहीतुं समर्थो अभवत्। तेन किं भवति? सर्वेपि मुखेनैव गृह्णन्ति इत्यर्थः। एतदनन्तरं स परमात्मा यो जगत् सृष्टवान्, जगत् सृष्ट्वा कुत्र वसति? जगति प्रवेशं करोति। कुत्र प्रविशति इति मन्त्रे उच्यते, पश्य। स ईक्षता कथम् इदं मदृते स्यादिति। स ईक्षत, एतदनन्तरं पुनरपि आत्मा ईक्षते कथं नु इदं मदृते स्यात्। इदम् इत्युक्ते इदं शरीरं लोकपालं जगत् सर्वम्, इदं जगत् सर्वं मदृते, ऋते इत्युक्ते विना, ऋते इति विना, ऋते इति शब्दः सदा पञ्चमी विभक्त्या एव गच्छति। पञ्चमी मदृते इत्युक्ते तद् मदृते तस्मादृते त्वदृते, ऋते ज्ञानान्न मुक्तिः एवं वाक्यमस्ति। ऋते ज्ञानात्, ज्ञानादृते, ज्ञानेन विना मुक्तिर्नास्ति इत्यर्थः। ज्ञानादृते पञ्चमी विभक्त्या गच्छति। अत एव मदृते स्यादिति, मदृते मया विना, मया विना इदं जगत् कथं स्थातुं शक्नोति इति आदौ चिन्तितवान्। ऐक्षत इत्युक्ते चिन्तितवान्, तर्कितवान्। अनन्तरं वाक्यं स ईक्षत, अन्वयं पठामि। सः परमेश्वरः ईक्षत इदं पिण्डं मदृते कथं नु स्यात्। कथं नु स्यात् इत्युक्ते कथं नु जीवेत् इति। मदृते मया विना कथं नु जीवेत् इति चिन्तयित्वा पुनरपि चिन्तयति स ईक्षत कतरेण प्रपद्या इति। एतत् चिन्तयित्वा पुनश्चिन्तयति कतरेण मार्गेण एतत् शरीरम् एतत् पिण्डं प्रविशानि। अतः स ईक्षत अहमेतस्मिन् कतरेण मार्गेण प्रपद्यै। प्रपद्यै इत्यस्य अर्थः प्रविशानि, कतरेण मार्गेण अहं प्रविशानि। स ईक्षत पुनरपि ईक्षत, ईक्षणमित्युक्ते चिन्तनम्। एवं यद् वाचा अभिव्याहृतं, यत् प्राणेन अभिप्राणितं, यच्चक्षुषा दृष्टं, यत् श्रोत्रेण श्रुतं, यदि त्वचा स्पृष्टं, यदि मनसा ध्यातं, यद्यपानेन अभ्यपानितं, यदि शिश्नेन विसृष्टम्, अथ कोऽहमिति इति। यदि स सङ्गातः मद्विना वाचा एव अभिव्याहृतं, मया विना एव अयं सङ्गातः अयं पिण्डः वाचा वक्तुम् अशक्नोत्। यदि प्राणेन एव अभिप्राणितं घ्राणेन, प्राणेन इत्युक्ते घ्राणेन, घ्राणेन मया विना अभिप्राणितम् इत्युक्ते आघ्रातम्, आघ्राणं कृतं। यदि चक्षुषा मया विना दृष्टं, यदि श्रोत्रेण श्रुतं, त्वचा स्पृष्टं, मनसा च ध्यातं, यदि अपानेन अभ्यपानितं, यदि शिश्नेन विसृष्टम्, अतः अहं कः, अहं कः इत्युक्ते मत् प्रयोजनं किम् इत्यर्थः। अतः कोऽहं, अथ कोऽहम् इत्युक्ते यदि मद्विना इन्द्रियैरेव द्रष्टुम् अशक्नोत् तदा मम प्रयोजनं किं, मया किं, मया किम् इत्युक्ते मत् प्रयोजनं किम् అంటే मया किं, मम प्रयोजनं किम् इति स ईक्षितः इति चिन्तितवान् इति चिन्तयित्वा ममापि प्रयोजनं भवेदिति तस्य आत्मनः प्रयोजनाय किमपि करोति। किं करोति अग्रे पश्यामः। आदौ भाष्यं पठामि। स एष लोकालोक नो लोकलोकपालसङ्घातस्थितं, लोकलोकपालानां सङ्घातः विराड्रूपः, तस्मिन् स्थितम् अन्ननिमित्तं कृत्वा, अन्ननिमित्तां कृत्वा तस्मिन् स्थितिम्, ओहो सङ्घातस्थितिं, सङ्घासस्य स्थितिः, स्थितिः इत्युक्ते सङ्घासस्य अवस्थानं, सङ्घातः अवस्थानं कथं भवति, अन्ननिमित्तेनैव तस्य अवस्थानं भवति, नो चेत् विनश्यति। अवस्थानम् इत्युक्ते जीवनं। विराड्रूपः अत्र व्यष्टिसमष्टि उभावपि, व्यष्टि च समष्ट्यौ, समष्ट्यौ समष्टौ यद्भवति तदेव व्यष्टौ अपि भवति, समष्ट्यां यद्भवति तदेव व्यष्ट्याम् अपि भवति। अत एव लोकालोक लोकलोकपालक सङ्घातः यो अस्ति तत् सङ्घातस्य अवस्थानम् अथवा जीवनं कथमकरोत्, अन्ननिमित्तमेव जीवनमकरोत्। अन्ननिमित्तां स्थितिं कृत्वा, भाष्यवाक्यं स एवं लोकालोक लोकलोकपालसङ्घातस्य स्थितिम् अन्ननिमित्तां कृत्वा, अन्ननिमित्तमेव तस्य स्थितिः, सदा अन्नं गृह्णीयात्, यदि अन्नं न गृह्णाति तदा जीवितुं न शक्नोति। तस्य अशनाया पिपासे अभूतम्, अनेन किं ज्ञायते, स संसारी इति ज्ञायते। अस्य लक्षणं संसारी इति ज्ञायते। कर्मकाण्डे अन्योपि उपयोगो भवति, अयं संसारी इति एकः ज्ञायते, एकः इम्प्लिकेशन् तात्पर्यं भवति। अन्यच्च तात्पर्यं निरन्तरं स अन्नम् अश्नीता, निरन्तरम् अन्नेन पोषणं कुर्यात्। यदि अन्नं न ददासि सङ्घातः न जीवति, न जीविष्यति, अन्नेन विना न जीविष्यति। अत एव प्रतिदिनम् अन्नं दातव्यं। समष्टिजीवाय व्यष्टिसङ्घाताय सङ्घाताय समष्टिसङ्घाताय च निरन्तरम् अन्नं दद्यात्, निरन्तरम् अन्नग्रहणं कुर्यात् इत्येव नियमः। अन्नेन विना न जीविष्यति, म्रियते एव। अस्तु, अन्ननिमित्तां कृत्वा पुरपौरतत्पालयितृस्थितिसमां स्वामीव ईक्षतः स्वामी इव। अन्ननिमित्तां कं कृत्वा लोकं लोकपालानां स्थितिम् अन्ननिमित्तं कृत्वा, अन्ननिमित्तां कृत्वा अनन्तरं पुरपौर तत्पालयितृस्थितिसमाम्। इक ईश्वरः स्वयं केन सम्बन्धेन वर्तते? स्वयं यथा पुरस्वामी राजा, पुरे सेवकमन्त्री सेनापत्यादीनां स्वकीयं स्थानं दत्वा तेभ्यो किमुच्यते जीविकां च दत्वा, तेभ्यः जीविकां च दत्वा स्वयं कुत्र वसति, किं करोति? स्वयं कुत्रचित् वसेत्। तत एव पुरपौर तत्पालयितृस्थितिसमां पुरस्य पौराणां च तत् पालयितृस्थितिसमं। ಅಂದರೆ ಪುರಸ್ಯ ಪಾಲಯಿತೃ, ಪೌರಾಣಾಮಪಿ ಪಾಲಯಿತೃ, ಪುರಸ್ಯ ಪೌರಾಣಾಂ ಚ ಪಾಲಯಿತೃಸ್ಥಿತಿಸಮಾಂ। पालयितृकः स्वयं, पालयित्रोः स्थितिः इत्युक्ते एक्सिस्टेन्स्। पालयितृस्थितिसमां स्वामि स्वां समां स्वामीव ईक्षितः। समां किं? पालयितृस्थितिसमां स्वामीव ईक्षतः। ईक्षत तः विसर्गः नास्ति। ईक्षत कथं नु केन? स्थितिसमां किं? पालयितृस्थितिसमां। तत् कस्य विशेषणम्? अन्ननिमित्तं विशेषणं। पालयितृस्थितिसमां सत्यं। तस्य अन्नदानेन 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 अन्नदानं केन समम्? अन्नदानं तत्र अन्नदानं केन समम् इत्युक्ते यथा यथा पुरपालकः पुरस्य पौराणाम् अथवा राजा, तस्य पालकः स्वामी, स्वामी राजा किं करोति? स्वकीयपुरस्य पुराणाञ्च अन्नं दत्त्वा तान् यथा पालयति तथा अयं पालयितृसमः। पालयितृसमां समां किं? स्थितिं, तेषां स्थितिम् अकरोत्। तेषां स्थितिं, तेषां लोकस्य लोकपालानां च स्थितिं कथम् अकरोत् इत्युक्ते पुरस्य पुरपालकानां च स्थितिं यथा राजा करोति तथा करोति इत्यर्थः। तेन साम्यं वदति अत्र, साम्यं वदति। समाम् इत्युक्ते यथा राजा पुरस्य पौराणां च पालनं करोति वेतनदानेन जीविकादानेन, तथा अन्नदानेन स्वामी इव। स्वामी इत्युक्ते राजा, राजावत् स्वामी इव इति, राजावत् एवम् अन्ननिमित्तं कृत्वा जीविकां दत्त्वा एवम् अचिन्तयतिति। स्वामी इव एतत् सर्वं कृत्वा तत्र अल्पविरामः तत्र न भवेत्, समाम् अनन्तरं न भवेत्। स्वामी इव ಅಂದರೆ स्वामी यथा पुरस्य पौराणां च जीविकां दत्त्वा तं पोषयति तथैव अयं लोकश्च लोकपालानां च स्थितिम् अन्ननिमित्तां कृत्वा अनन्तरं चिन्तयति। स्वामी इव चिन्तयति कृत्वा पश्चात् चिन्तयति इति पश्चात् शब्दः तत्र पश्चात् भवेदिति मूलमन्त्रे अस्ति किम्? नास्ति, नास्ति। तत् पश्चात् एवमीक्षत। कथमीक्षत? कथं नु मदृते स्यात् इति मूलवाक्यं। मन्त्रस्थपदं, मन्त्रस्थवाक्यम् एवमस्ति। कथं नु मदृते स्यात्, तस्य व्याख्यानमिदं। कथं नु ಅಂದರೆ ಕೇನ ಪ್ರಕಾರೇಣ, ಕಥಂ ನು ಇತ್ಯುಕ್ತೆ ಕೇನ ಪ್ರಕಾರೇಣ ಇತಿ ವಿತರ್ಕ. ಕಥಂ ನು ಅಂದರೆ ಹೇಗೆ ಮಾಡ್ತಾನಪ್ಪ, ಹೇಗೆ ಎಂದು ಇತಿ ವಿತರ್ಕಯನ್ನಿತ್ಯುಕ್ತೆ ಅಂತಹ ಆತ್ಮನಿ ಏವ ಏವಂ ವಿತರ್ಕಂ ಕರೋತಿ. ವಿತರ್ಕಮಿತ್ಯುಕ್ತೆ ಊಹಾ, ವಿತರ್ಕಮಿತ್ಯುಕ್ತೆ ಊಹಾ. ಆತ್ಮನ್ನೇವ ಕಥಂ ನು, ಕಥಂ ನು ಸ್ಯಾತ್, ಹೇಗಾಗುತ್ತದೆ ಎಂದು, ಅಬ್ಬಾ ಹೇಗಾಗುತ್ತದೆ ಇತಿ ಯೋಚನಾ ಇತಿ ಚಿಂತನಂ. ಕಥಂ ನು ಕೇನ ಪ್ರಕಾರೇಣ ಇತಿ ವಿತರ್ಕನಂ ವಿತರ್ಕಯತಿ. ವಿತರ್ಕಯತಿ ಇತ್ಯುಕ್ತೆ ಚಿಂತಯತಿ ಆತ್ಮನ್ಯೇವ. ಇದಂ ಮದೃತೆ, ಇದಂ ಇದಂ ಇತಿ ಮಯಾ ಯೋಜಿತಂ. ಕಥಂ ನು ಕೇನ ಪ್ರಕಾರೇಣ ಇತಿ ವಿತರ್ಕಯನ್ ಮದೃತೆ ಮಾಂ ಅಂತರೇಣ, ಮದೃತೆ ಮಾಂ ಅಂತರೇಣ ಪುರಸ್ವಾಮಿನಂ. ಮಾಂ ಅಂತರೇಣ ಇತ್ಯುಕ್ತೆ ಮಾಂ ಇತಿ ಕಃ? ಅಹಂ ಪುರಸ್ವಾಮಿ. ಈಶ್ವರಃ ಯೋ ಜಗದಸೃಜತ್, ಯೋ ಜಗದಸೃಜತ್ ತಸ್ಯ ಸ್ವಾಮಿ, ಜಗತಃ ಸ್ವಾಮಿ. ಮದ್ವಿನಾ ಮಯಾ ಅಂತರೇಣ ಅಂತ ಮಾಂ ಅಂತರೇಣ ಮಯಾ ವಿನಾ, ಮಯಾ ವಿನಾ ಕಥಂ ಜೀವಿತುಂ ಶಕ್ನೋತಿ? ಯದಿದಂ ಕಾರ್ಯಕರಣಸಂಘಾತಕಾರ್ಯಂ, ಕಾರ್ಯಕರಣಸಂಘಾತಕಾರ್ಯಂ ವಕ್ಷಮಾಣಂ ಕಥಂ ನು ಖಲು ಮಾಮಂತರೇಣ ಸ್ಯಾತ್ ಇತಿ. ಮಾಮಂತರೇಣ ಕಥಂ ಜೀವೇತ್? ಕುತಃ ಸಂದೇಹಃ? ಮದ್ವಿನಾ ನ ಜೀವತಿ ಇತಿ ಸಂದೇಹಃ ಕಿಮರ್ಥಃ ಇತಿ ಪೃಷ್ಟೇ ಸಂಘಾತಾನಾಂ ಪರಾರ್ಥತ್ವಾತ್ ಇತಿ ನಿಯಮೋ ಅಸ್ತಿ. ಸಂಘಾತಃ, ಸಂಘಾತಃ ಇತ್ಯುಕ್ತೆ ಜಡರೂಪಃ, ಜಡರೂಪಸಂಘಾತಃ ಚೈತನ್ಯೇನ ವಿನಾ ನ ತಿಷ್ಠತಿ. अस्य उदाहरणं भाष्यकारैः अन्यत्र दत्तं। यथा गृहं निर्मितं, निर्मितं गृहं गृहस्वाम्यर्थमेव भवति। गृहस्वामिं विना गृहाभ्यन्तर गृहान्तर्गतविविधपदार्थाः एकत्र स्थातुं न शक्नुवन्ति। विविध अवयवाः एकत्र सम्भूय तिष्ठन्ति। यथा पुरे पौराः इत्युक्ते तत्र कार्यकर्तारः, अधिकारिणः, सामान्यजनाश्च। पुरजनाः कथं जीवन्ति? स्वामिनि सति पुरजनाः पौराः जीवितुं शक्नुवन्ति। अन्यच्च उदाहरणं सङ्घातस्य। अत्र देहसङ्घातः, देहेन्द्रियाणां सङ्घातः आत्मनि सत्येव भवति। इन्द्रियाणि परस्परसहकारेण कथं जीवन्ति, किमर्थं जीवन्ति? अत्र पुरस्वामी अस्ति, पुरस्वामी जीवः अस्ति। जीवार्थमेव एते परार्थाः, परार्थाः इत्युक्ते पराधीनाः, स्वतन्त्रं स्वार्थं न जीवन्ति। देहः हस्तपादादयः स्वयं न जीवन्ति, हस्तपादादयः स्वाम्यर्थं जीवार्थमेव जीवन्ति, जीवार्थं कार्यञ्च कुर्वन्ति। इन्द्रियाणि स्वाम्यर्थमेव कार्याणि कुर्वन्ति, कार्यं कुर्वन्ति। एवमेव कार्यकरणसङ्घातकार्यं, कार्यकरणसङ्घातकार्यं किं? कार्यम् इत्युक्ते सर्वव्यवहारः, जीवनं। कार्यकरणसङ्घातस्य कार्यं, कार्यमित्युक्ते स्वकर्म, तस्य जीवनमेव, व्यापारः एव। कार्यकरणसङ्घातस्य व्यापारः वक्ष्यमाणं। व्यापारं किम् इति अग्रे वक्ष्यते, अग्रे वक्ष्यते। कथं नु खलु मामन्तरेण स्यात्? किं स्यात्? व्यापारः। कार्यकरणसङ्घातस्य व्यापारः मद्विना कथं स्यात्? कार्यकरणसङ्घातस्य व्यापारः इत्युक्ते जीवनमेव। कार्यकरणसङ्घातस्य व्यापारः अथवा जीवनं मद्विना कथं स्यात्? कुतो न भवेत्? मद्विना, स्वामिना विना कुतो न भवति इत्युक्ते परार्थं सत्। कार्यकरणसङ्घातः परार्थः, तत् परार्थं सत्। सत् इति नपुंसकलिङ्गः। कस्य विशेषणं? कार्यमिति। कार्यकरणसङ्घातकार्यं परार्थं सत्। कार्यमिति नपुंसकम्, अत एव परार्थं सत् इत्युक्तम्। व्यापारः इति उच्यते। कार्यकरणसङ्घातव्यापारः परार्थः सन् इति वक्तव्यं भवति। अत्र कार्यकरणसङ्घातस्य व्यापारः, यदि व्यापारशब्दः पुंलिङ्गशब्दः प्रयुज्येत तदा किं भवेत्? परार्थः सन् इति वक्तव्यम्। अत्र तु नपुंसकत्वात् परार्थं सत् इति उक्तं। कार्यकरणसङ्घातकार्यं परार्थं सत् कथं नु मद्विना भवति? मद्विना न भवति। यदि अनन्तरं पुनरपि सन्देहः, तद् व्यापारं किं? स व्यापारः कः? व्यापारः कः? कार्यकरणसङ्घातस्य कार्यम् अथवा व्यापारः। कार्यकरणसङ्घातस्य व्यापारः को व्यापारः अस्ति? किं किम् अस्ति कार्यं? कार्यकरणसङ्घातस्य इत्युक्ते, सङ्घात इत्युक्ते अवयवानां समूहः। तत्र एकैकस्य अवयवस्य कार्यमुच्यते अत्र मन्त्रे। एकैक अवयवस्य कार्यम्, एतत् कार्यं कथं कृतम्, एतत् कार्यं कथं कृतं, मद्विना एतत् कार्यं कथं भवति इति। अत्र यदि वाचा अभिव्याहरणं, मन्त्रं पठामि पश्य। वाचा अभिव्याहरणं, प्राणेन अभिप्राणनं, चक्षुषा दर्शनं, श्रोत्रेण श्रवणं, वाचा स्पर्शनं, मनसा ध्यानं। तदहं शब्दं विभक्तिं विपरिणम्य अहं पठामि। अपानेन अभिपाननं, मन्त्रं पठामि साक्षादेव। शिश्नेन विसर्जनम्, एतत् सर्वं मद्विना कथं चलति? अथ कोऽहम् इत्युक्ते अत्र प्रश्नः, यदि एतत् स्वयं कर्तुं शक्नोति किं मम प्रयोजनम् इति शब्दार्थः। किन्तु तत्र किञ्चित् तात्पर्यं मद्विना कथं कर्तुं शक्नोति इत्यर्थः। अत्र पश्य, अस्माकं शरीरं पश्य। यदि मम चक्षुः द्रष्टुं शक्नोति, यदि चक्षुरेव द्रष्टुं शक्नोति मम किं प्रयोजनं? यदि मम चक्षुरेव स्वयं द्रष्टुं शक्नोति मम किं प्रयोजनं? यदि मम हस्तं स्वयमेव गृह्णाति, यदि मम पादः स्वयमेव चलति, अहं किमर्थोऽस्मि? मम अवस्थानस्य प्रयोजनं किम्? अस्य अर्थः मद्विना तच्चलितुं न शक्नोति, हस्तः ग्रहीतुं न शक्नोति, चक्षुः द्रष्टुं न शक्नोति, पादः चलितुं न शक्नोति मद्विना। मद्विना इत्युक्ते जीवेन विना, आत्मना विना, आत्मना विना देहेन्द्रियसङ्घातान्तर्गत अवयवाः, सङ्घातान्तर्गत अवयवाः मद्विना चलितुं, कार्यं कर्तुं, व्यापारं कर्तुं न शक्नुवन्ति। अत्र वाक्यप्रयोगः एवमस्ति, यदि पादः चलितुं शक्नोति मम प्रयोजनं किम्? कोऽहमत्र? अस्य तात्पर्यं मद्विना ते चलितुं न शक्नुतः। एतद् व्यापारं, सङ्घातस्य यद् व्यापारमस्ति, सङ्घातस्य यो व्यापारः अस्ति, सङ्घातस्य यो विविधः व्यापारः अस्ति, अयं विविधव्यापारः चलितुं न शक्नोति मया विना, मया विना चलितुं न शक्नोति इति। अत एव यदि वाचा अभिव्याहृतम् इत्यादि मन्त्रेण उक्तं। मन्त्रेण किमुक्तम्? अस्य भाष्यकारः ब्रूते, भाष्यकारः तं मन्त्रस्य तात्पर्यं किञ्चित् अन्यत् तात्पर्यं करोति। तेषां व्यापारम् एतदस्ति, एतद् व्यापारम् అంటే अयं व्यापारः अस्ति, अयं सर्वोऽपि व्यापारः मद्विना न चलति इत्यर्थः। अत्र शब्दार्थः एवमस्ति, विविध इन्द्रियाणां विविध अवयवानाम् अयं व्यापारः यदि स्वयमेव चलति मम प्रयोजनं किम् इति साक्षाद् वाक्यं। तस्य तात्पर्यं मम प्रयोजनं कित्युक्ते मद्विना कथं कर्तुं व्यापारं कर्तुं शक्नुवन्ति, न शक्नुवन्ति इति अन्ततो तात्पर्यं। यदि स्वयमेव व्यापारं कर्तुं शक्नुवन्ति तद् मम प्रयोजनं नास्ति। अस्य तात्पर्यम् एतत्तु साक्षात् वचनार्थम्, एतत् वाच्यार्थं, किन्तु तात्पर्यार्थं कथं स्वयमेव कर्तुं शक्नुवन्ति मम प्रयोजनं किम् इत्यस्य अर्थः मद्विना ते न कर्तुं शक्नुवन्ति इत्येव अर्थः। यदि वाचा अभिव्याहृतम् इत्यादि केवलमेव वाग्व्यवहरणादि तन्निरर्थकं, मद्विना तन्निरर्थकं। मद्विना चक्षुः कस्मै प्रयोजनाय पश्यति, किं फलाय पश्यति? चक्षुः पश्यति, किमर्थं पश्यति? आत्मनः उपयोगाय, आत्मनः ज्ञानायैव पश्यति। तद् आत्मनः एव उपयोगः। दर्शनं कस्योपयोगाय? आत्मनः उपयोगाय। हस्तः गृह्णाति कस्य? हस्तः हस्तार्थं गृह्णाति किं? हस्तं गृहीत्वा किं करोति? हस्तः पुस्तकं गृहीत्वा किं करोति? चक्षुः रूपं दृष्ट्वा किं करोति? रूपेण न तस्य किमपि प्रयोजनं, चक्षुषः न किमपि प्रयोजनं। चक्षुः गृह्णाति चेत् किं कस्य प्रयोजनाय गृह्णाति? आत्मनः प्रयोजनाय। अन्तःस्थितस्य देहेन्द्रियादीनाम् अन्तः स्वामित्वेन स्थितस्य चैतन्य आत्मनः, जीवः चैतन्यात्मा अस्ति, चैतन्यात्मनः प्रयोजनायैव इन्द्रियाणि कार्यं कुर्वन्ति स्वस्वकार्यम्। अत एव ते परार्थाः, ते इन्द्रियादयः परार्थाः। आत्मैव स्वार्थं जीवति, स्वार्थम् इत्युक्ते आत्मार्थं जीवति। आत्मा एकः एव स्वतन्त्रः आत्मार्थं जीवति, अन्ये सर्वे परार्थाः जीवन्ति। आत्मा यथा रथं गच्छति, रथः किमर्थं गच्छति? रथस्वाम्यर्थं गच्छति। रथस्वामिनः अभावे रथं कस्मै उपयोजनाय गच्छति? गृहं कस्मै प्रयोजनाय तत्र भवति? गृहं स्वामिनः प्रयोजनाय, रथं रथस्वामिनः प्रयोजनाय, देहः देहस्वामिनः प्रयोजनाय। देहस्वामी एव स्वतन्त्रः। स्वतन्त्रः इत्युक्ते यो स्वयं प्रयोजनाभिलाषी। प्रयोजनवान् इत्यर्थः। स्वार्थः स्वतन्त्रः इत्युक्ते प्रयोजनवान्, इन्द्रियादीनां प्रयोजनं नास्ति। अन्नं पचित्वा पात्रे स्थाप्यते, भाजने स्थाप्यते। भाजनं किं करोति? क्षीरं वा भाजने स्थापितं क्षीरं किं करोति? स्वयं पिबति किं? भाजनं स्वयं पिबति किं? भाजनं पातुं न शक्नोति। तत् पात्रसहायेन पात्रे जलं पात्रे क्षीरं पूरयित्वा तस्य स्वामी पिबति। पानसमर्थः भोक्ता जीवः एव भोक्ता, इन्द्रियादयो भोक्तारो न भवन्ति। सङ्गातस्य भोक्तृत्वं नास्ति, सङ्गातस्वामिनः एव भोक्तृत्वमस्ति। अत एव सङ्गातस्वामि भोगसाधनमेव एतत्। देहेन्द्रियादिसङ्गातः भोगसाधनमेव कर्मसाधनञ्च। भोगसाधनं कर्मसाधनं कस्य कर्मणः? जीवस्यैव। जीवस्य कर्मणः साधनं जीवस्य भोगसाधनम्। अत एव सङ्घातानां परार्थत्वात् सङ्घातस्य परार्थत्वं पूर्वमेव उक्तमिति भाति। उक्तं किम्? उक्तं चेत् अग्रे गच्छामि, नो चेत् किञ्चित् विस्तरेण वक्तव्यम्। विस्तरेणापि उक्तमेव अधुनापि। यदि वाचा अभिव्याहृतं, वाचा अभिव्याहृतम् इत्युक्ते वागेव, यदि वागेव मद्विना स्वयं व्याहर्तुं शक्नोति, व्याहर्तुं शक्नोति, आत्मनः प्रयोजनमपि व्याहरणेन किं साधयति? व्याहरणमित्युक्ते मुखेन कथनं, शब्दोच्चारणेन किं साधयति? यदि स्वयमेव साधयति मम किं प्रयोजनं, मया किं प्रयोजनम् इति वाचाभिव्याहृतम् इत्यादि। केवलमेव वाग्व्यवहरणादि तत् निरर्थकं न कदाचन भवेत्। तत् निरर्थकं न कदापि भवेत्। वाचः व्यवहारः वागादीनां व्यवहारादिकर्म, व्याहरणादिकर्म, वागादीनाम् इन्द्रियाणां व्याहरणादयः व्याहरणादीनि कार्याणि निरर्थकं न कदाचित् भवति। कस्यचित् प्रयोजनायैव भवति, निष्प्रयोजनं न भवति इत्यर्थः। चक्षुः निष्प्रयोजनं न पश्यति, कस्यचित् प्रयोजनाय पश्यति। निष्प्रयोजनं कथा? निष्प्रयोजनमित्युक्ते स्वामिना विना न कदाचित् भवति इत्यर्थः। प्रयोजनं कः? प्रयोजनाभिलाषी एव अत्र तिष्ठति। निरर्थकं न कथञ्चन भवेदित्युक्ते निष्प्रयोजनं न कदाचित् भवति, सप्रयोजनमेव भवति इत्यर्थः। सप्रयोजनं भवति इत्युक्ते तस्य प्रयोजनाभिलाषी अस्ति इत्यर्थः। तस्य प्रयोजनाभिलाषी अस्ति कः? जीवः अस्ति। तस्य प्रयोजनाभिलाषी जीवः अस्ति। यदि वाचा अभिव्याहृतम् इत्यादि केवलमेव वाग्व्यवहरणादि तन्निरर्थकं न कथञ्चन। वाग्व्यवहरणमा वाग्व्याहरणमा, तत्र दोषः इति भाति। 51 व्यवहरणादि इत्युक्तं वाग्व्यवहरणादि नो व्याहरणादि भवेत्। ವಾಗ್ವ್ಯವಹರಣಾದಿ ತಪ್ಪಾಗ್ತದಪ್ಪ. ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ಕಥನಮಪ್ಪ, ಹೇಳುವುದು. ವಾಗ್ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ವಾಚಾ ಕಥನಂ. ಕೇವಲಮೇವ ವಾಗ್ ವ್ಯವಹರಣಾದಿ ಸ್ವಾಮೀಜಿ ಹಾಗೆ ಬರ್ಕೊಂಡರು. ಅದು ಬೈ ಮಿಸ್ಟೇಕು ಆಗಬಹುದು ಅನಿಸುತ್ತದೆ. ವಾಗ್ವ್ಯವಹರಣಾದಿ ವಾಗ್ವ್ಯಾಹರಣಂ ಅಂದರೆ ಹೊಂದುತ್ತದೆ. ಏಕೆಂದರೆ ಅಭಿವ್ಯಾಹೃತಂ ಎಂದು ಮೇಲೆ ಹೇಳಿದ್ದಾರಲ್ಲ, ಅಭಿವ್ಯಾಹೃತಂ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ವ್ಯಾಹರಣಂ ಇತಿ ಭವೇತ್. ವ್ಯಾಹೃತಂ ಇತ್ಯುಕ್ತೆ ವ್ಯಾಹರಣಂ. ವ್ಯಾಹರಣಂ ಅಂದರೆ ಬಾಯಿದಿಂದ ಹೇಳುವುದು, ಮುಖೇನ ಕಥನಂ. ವ್ಯವಹಾರಃ ಇತ್ಯುಕ್ತೆ ಸಾಮಾನ್ಯ ಕ್ರಿಯಾ, ಸರ್ವೇಷಾಂ ಭವತಿ. ಓಕೆ, ಅದತ್ತ ವಾಚಾ ಕಥನಮಪಿ ವ್ಯವಹಾರ ಏವ, ವಾಚಾ ಕಥನಮಪಿ ವಾಗ್ವ್ಯಾಪಾರೋ ವಾ ಭವೇತ್. ಇಲ್ಲಿ ವ್ಯವಹರಣಂ ಅಪೇಕ್ಷೆಯ ವ್ಯಾಪಾರ, ವಾಗ್ವ್ಯಾಪಾರಃ ವಾಗ್ವ್ಯಾಹರಣಂ ವಾ ಭವೇತ್. ವ್ಯಾಹರಣಂ ಅಂದರೆ ಹೇಳುವುದು, ವ್ಯಾಪಾರ ಅಂದರೆ ಫಂಕ್ಷನ್. ವಾಗ್ವ್ಯಾಪಾರ ಅಥವಾ ವಾಗ್ವ್ಯಾಹರಣಂ ಇತ್ಯುಕ್ತೆ ಹೇಳುವುದು, वाग्व्यापारः इत्युक्ते ಫಂಕ್ಷನಿಂಗು, ಇದು ವ್ಯವಹರಣಂ ಇತ್ಯುಕ್ತೆ it is also function, but it's too broad ಆಗಿಬಿಡ್ತದೆ. ಅತಿ ಅತಿ ಸಾಮಾನ್ಯೋ ಭವತಿ. ಬ್ರಾಡ್ ಇತ್ಯುಕ್ತೆ ಸಾಮಾನ್ಯೋ ಭವತಿ. ಅಸ್ತು ಸಾಮಾನ್ಯಂ ಭವೇತ್ ಭಾಷ್ಯಕಾರೇಣೈವ ತಥಾ ಪ್ರಯುಕ್ತೋ ಭವೇತ್. ಅಸ್ತು ನಾಮ ತತ್ ನಿರರ್ಥಕಂ ನ ಕಥಂಚನ ಭವೇತ್. ಬಲಿಸ್ತುತ್ಯಾದಿವತ್, ಬಲಿಸ್ತುತ್ಯಾದಿವತ್, ಬಲಿ ಸ್ತುತಿ ಇತ್ಯುಕ್ತೆ ಸ್ತೋತ್ರಂ. ಯಥಾ ಗ್ರಾಮಜನಾः ಅಥವಾ ಪುರಜನಾः ಸ್ವಾಮಿನಾಂ ಕೃತೆ ಕಾರ್ಯಂ ಕುರ್ವಂತಿ, ಸ್ವಾಮಿನೇ ಬಲಿಂ ದದಾತಿ ಸ್ತುತಿಂ ಚ ಕುರ್ವಂತಿ. ಬಲಿಂ ಚ ದದತಿ, ಬಲಿಂ ದದತಿ ಕೆ ಪುರವಾಸಿನಃ. ಪುರವಾಸಿನಃ ಕಾರ್ಯಕರ್ತಾರः ಅಧಿಕಾರಿಣಃ ಪುರಸ್ವಾಮಿನೇ ಬಲಿಂ ದದತಿ ಸ್ತೋತ್ರಂಚ ಕುರ್ವಂತಿ. ಪೌರವಂದ್ಯಾದಿಭಿಃ ಪೌರಾः ಬಲಿಂ ದದತಿ. ಸಿ ಪೂರ್ವಕಾಲೆ ಯತೆ ಪುರವಾಸಿನಃ ಪುರಸ್ವಾಮಿನೇ किमुच्यते तत् ट्याक्स् ददति खलु, तदेव बलिदानं. बलिदानम् इत्युक्ते ट्याक्स् प्रदानं. ट्याक्स् इति किमुच्यते? करः, करं दीयते, करं न केवलं करं, किमपि अन्यन्नाम अस्ति, नाम न स्मरामि. सो करं ददति, सो पौराः ददति. स्तोत्रं के कुर्वन्ति? वन्द्यादयः, वन्दिनः जानासि? सो वन्द्यादिभिः पौरवन्द्यादिभिः बलिस्तुत्यादिकं. तत्र पश्य, बलिस्तुत्यादिवत् पौरवन्द्यादिभिः, तेनैव क्रमेण पश्यत्. पौरैः पौरैः बलिर्दीयते, वन्द्यादिभिः स्तोत्रं क्रियते. एवं स्तोत्रादिभिः बलिस्तुत्यादिवत् प्रयुज्यमानं, प्रयुज्यमानम् इति क्रियमाणं. बलिस्तुत्यादयः पौरवन्द्यादिभिः क्रियमाणं तत्सर्वं किमर्थं भवति? आत्मने. यथा स्वामिं विना स्वामिं विना वन्दी स्तोत्रं करोति किं? स्वामिनं विना स्तोत्रं न कर्तुं शक्नोति. स्वामिनं विना पुरजनाः पुरस्य कार्यकर्तारः बलिं कस्मै ददति? एवं बलिदानमेव तेषां कर्म. चक्षुः किं करोति? रूपम् आनीय बलिं ददाति. रूपं पश्यति इत्युक्ते को अर्थः? रूपज्ञानम् आनीय स्वामिने ददाति. श्रोत्रं किं करोति? शब्दज्ञानम् आनीय स्वामिने ददाति. हस्तं किं करोति? पदार्थं गृहीत्वा स्वामिने ददाति. पादः किं करोति? स्वाम्यर्थं चलति. एवं सर्वाणि अपि इन्द्रियाणि स्वकार्यं कुर्वन्ति, तत्तत् कार्यं स्वस्वकार्यं कुर्वन्ति. किमर्थं? स्वामिनः प्रयोजनायैव कुर्वन्ति. तदेव बलिदानं नाम. स्वामिनः प्रयोजनाय यत् कार्यं कुर्वन्ति तदेव बलिदानं. बलिदानम् इत्युक्ते को अर्थः? चक्षुः बलिं ददाति, किं? रूपबलिं ददाति, रूपज्ञानं ददाति, तदेव बलिदानं. स्वकार्यकरणमेव बलिदानं, सेवाकरणमेव बलिदानं. स्वसेवा, इन्द्रियस्य सेवा कस्मै? स्वामिने एव भवति. एवं स्वाम्यर्थं सेवां करोति. स्वामिनां विना सेवा कस्मै करोति? आत्मने करोति. आत्मने कर्तुं न शक्नोति. सि अन्नं पच्यते चेत् किमर्थं पच्यते? यदि कश्चन अत्ता भवेत्, अत्ता इत्युक्ते अशिता, अत्ता जानासि? कश्चन अत्ता भवेत्, अशिता भवेत्, तदर्थमेव अन्नभक्षकायैव अन्नं क्रियते. भक्षः एव नास्ति, किमर्थम् अन्नं? तत्र यन्त्रः अस्ति, यन्त्रः स्वयं करोति किम् अन्नं? कश्चन गृहस्वामी वा अतिथि वा कश्चन आगच्छति अन्नभक्षणाय, तदर्थम् अन्नं क्रियते. अथवा अन्नं स्वयं भवति किं? स्वयं न भवति, कस्मैचित् प्रयोजनायैव क्रियते. स्वाम्यर्थं स तु एवं प्रयुज्यमानम् एतत् यथा बलिदानं, स्तोत्रपठनं, स्तोत्रकरणम् एतत् सर्वं स्वाम्यर्थं यथा भवति, स्वामिनं विना एतानि कार्याणि न भवन्ति. स्वामिनमन्तरेण असत्येव स्वामिनः, स्वामिनमन्तरेण इति उक्तं भाष्य. असत्येव स्वामिनः इति प्रकोष्ठे उक्तं मया लिखितमिति भाति. ओहो ओहो, स्पष्टार्थं कदाचित् भाष्यकारः ब्रूते स्वामिनम् अन्तरेण इत्युक्ते असत्येव स्वामिनि, करेक्ट्, अनावश्यक एके। सी असत्येव स्वामिनि स्वामिनमन्तरेण निरर्थकं भवेत् इति तेन योजनीयम्। अत्र भाष्यकारः क्लिष्टान्वयः, तत् तत् निरर्थकं न कथञ्चन भवेत् असत्येव स्वामिनि। यथा बलिस्तुत्यादि ओहो तद्वत् तद्वत् इति इदु प्रश्नचिह्नं किमर्थम् उक्तम् इत्युक्ते असत्येव स्वामिनीति भवेत्, असत्येव स्वामिनि तस्यैव स्पष्टार्थमुक्तमिति भाति। स्वामिनम् अन्तरेण इत्युक्ते असत्येव स्वामिनी इति स्पष्टम्, अथवा केनचित् लेखकप्रमादाद्वा लिखितं भवेत्, किन्तु स्पष्टार्थम् अन्यदपि वाक्यं लिखितं चेत् न दोषाय, किन्तु दोषः तत्र नास्ति। तत् स्पष्टार्थं लिखितमिति वक्तुं शक्यते, किन्तु तद्वदिति अनपेक्षितं भाति। कुतः? बलिस्तुत्यादिवत् इति वत् इति पूर्वमेव उक्तं, तत्र वत् इत्युक्त्वा पुनः तद्वत् इति कथनम् अनपेक्षितं। तत्र तद्वत् इति लेखितव्यं चेत् उपादेयं चेत् उपादानम् इति स्वीकरणं, तद्वदिति स्वीकर्तव्यं चेत् बलिस्तुत्यादि एवमेव वक्तव्यं, वत् इति अनपेक्षितं। तत्र वत् वत् इति द्विधा भवति, वत् वत् इति द्विः आयाति, द्विधा न द्विः, द्विधा इत्युक्ते टु डिविजन् आगुत्तदे, द्विः आयाति। सि बलिस्तुत्यादि पौरवन्द्यादिभिः प्रयुज्यमानं तत्र वत् शब्दो न भवेत्, तत्र वदन्तो भवति चेत् अत्र तद्वत् अनपेक्षितं। स्पष्टार्थं बालानां स्पष्टार्थं तत्र बलिस्तुत्यादि एवमेव वक्तव्यं, वत् शब्दः अनपेक्षितः। तत्र बलिस्तुत्यादि पौरवन्द्यादिभिः प्रयुज्यमानं स्वाम्यर्थं सत् स्वामिनमन्तरेण असत्येव स्वामिनि न कथञ्चन भवेदिति, तत् निरर्थकं न कथञ्चन भवेत्, तेन योजनीयम्। ಅಲ್ಲಿ ಸಿ न कथञ्चन भवेदनन्तरम् अल्पविरामो अस्ति, मया अल्पविरामो स्थापितः, श्रीचरणैरपि अल्पविरामः एव कृतः किम्? अस्तु, अल्पविरामापेक्षया तत्र दीर्घरेखा भवेत्। दीर्घरेखायाः तात्पर्यम् इदं वाक्यम् अत्र विच्छिन्नं भवति, मध्ये किमपि अन्यदायाति। ओ ओ समयो जातः, ओ सारि, ओके, अनन्तरम् ओके अनेन समापयामि। अत्र ऊर्ध्वरेखा दीर्घरेखा लिखिता चेत् तस्य अर्थः अत्र वाक्यं विच्छिन्नं भवति, अनन्तरं पुनरपि दीर्घरेखा लेखितव्या, पुनरपि कुत्र तद्वत् इति, तद्वत् अनन्तरं पुनर्लेखा, तेन किं भवति नो पुनर्लेखं तत्र न प्रयुज्यमानं स्वाम्यर्थं सत् तत्र स्वाम्यर्थं सत् अनन्तरं पुनर्लेखा रेखा चेत् लिखिता चेत् तत्र न कथञ्चन भवेत् स्वामिनमन्तरेण इति तद् योजयितुं शक्यते। ओके, अस्तु, समयो जातः, श्वो वक्ष्यामि एतद् वाक्यं पुनरपि। This punctuation there is a very beautiful idea. तत् दीर्घरेखा भवेत्, दीर्घरेखा यदि मया लिख्यते एते DTP कर्तारः नावगच्छन्ति, तद् ವಾಕ್ಯಂ ಯೋಜಯಂತಿ, ಅದು ಏನೇನೋ ಮಾಡಿಬಿಟ್ಟು ಅರ್ಥವಾಗದಂತೆ ಮಾಡ್ತಾರೆ. ಈ ದೀರ್ಘರೇಖಾದು ಮೀನಿಂಗ್ ಇವರಿಗೆ ಯಾರಿಗೂ ಅರ್ಥವಾಗ್ತಾ ಇಲ್ಲ, ಪಂಕ್ಚುವೇಷನೇ ಗೊತ್ತಿಲ್ಲದವರು DTP ಜನರು ಆಗ್ತಾ ಇದ್ದಾರೆ. DTP fellows first punctuation ಕಲಿಯಬೇಕು. ನಾನು ಹೇಳಿಕೊಡ್ತೀನಿ. ಏತತ್ ಸಮಾಪ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.